श्रीविष्णुस्तोत्रम् श्रुत्वा तस्य तु देवर्षेर्वाक्यं वाक्यविशारदः प्रोवाच भगवान् विष्णुर्नारदं जगतो गतिः। भगवानुवाच हन्त ते कथयिष्यामि मुने दिव्यामनुस्मृतिं मरणो यामुनस्मृत्य प्राप्नोति परमां गतिम्। ओंकारमादितः कृत्वा मामुनुस्मृत्य मन्मनाः एकाग्रप्रयतो भूत्वा इदं मन्त्रमुदीरयेत्। अव्यक्तं शाश्वतं देवमनन्तं पुरुषोत्तमं प्रपद्ये प्राञ्जलिर्विष्णुमच्युतं परमेश्वरं पुराणं परमं विष्णुमद्भुतं लोकभावनं प्रपद्ये पुण्डरीकाक्षमीशं भक्तानुकम्पिनं लोकनाथं प्रपन्नोऽस्मि अक्षरं परमं पदं भगवन्तं प्रपन्नोऽस्मि भूतभव्यभवत्प्रभुं स्रष्टारं सर्वभूतानाम् अनन्तबलपौरुषं पद्मनाभं हृषीकेशं पपद्ये सत्यमव्ययं हिरण्यगर्भं भूगर्भम् अमृतं विश्वतोमुखम् अभास्वरमनाद्यन्तं प्रपद्ये भास्करद्युतिं सहस्रशिरसं देवं वैकुण्ठं तार्क्ष्यवाहनं प्रपद्ये सूक्ष्ममचलं वरेण्यमभयप्रदं नारायणं नरं हंसं योगात्मानं सनातनं शरण्यं सर्वलोकानां प्रपद्ये ध्रुवमीश्वरं। यः प्रभुः सर्वलोकानां येन सर्वमिदं ततं चराचरगुरुर्देवः स नो विष्णुः प्रसीदतु। यस्माज्जातः पुरा ब्रह्मा पद्मयोनिः पितामहः प्रसीदतु स नो विष्णुः पिता माता पितामहः। यः पुरा प्रलये प्राप्ते नष्टे लोके चराचरे एकत्तिष्ठति योगात्मा स नो विष्णुः प्रसीदतु। चतुर्भिश्च चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां स नो विष्णुः प्रसीदतु। पर्जन्यः पृथिवी सस्यं कालो धर्मः क्रियाफलं गुणाकरः स नो बभ्रुर्वासुदेवः प्रसीदतु। योगावासनमस्तुभ्यं सर्वावासवरप्रद यज्ञगर्भमहाभाग पञ्चयज्ञनमोऽस्तु ते। चतुर्मूर्ते जगद्धाम लक्ष्म्यावासवरप्रद सर्वावासनमस्तेस्तु साक्षिभूतजगत्पते। अजेयखण्डपरशो विश्वमूर्ते वृषाकपे त्रिगर्ते पञ्चकालज्ञ नमस्ते ज्ञानसागर। अव्यक्तादन्नमुत्पन्नमव्यक्ताद्यः परः प्रभुः यस्मात् परतरं नास्ति तमस्मि शरणं गतः। चिन्तयतो हि यं नित्यं ब्रह्मेशा आदयः प्रभुं निश्चयं नाधिगच्छन्ति तमस्मि शरणं गतः। जितेन्द्रिया महात्मानो ज्ञानध्यानपरायणाः यं प्राप्य न निवर्तन्ते तमस्मि शरणं गतः। एकांशेन जगत्सर्वं यो वष्टभ्यविभूस्थितः अग्राह्यो निर्गुणः शास्ता तमस्मि शरणं गतः। दिवाकरस्य सौम्यं हि मध्ये ज्योतिरवस्थितं क्षेत्रज्ञमिति यं प्राहुः स महात्मा प्रसीदतु। अव्यक्तमनवस्थानो दुर्विज्ञेयः सनातनः आस्थितः प्रकृतिं भुङ्क्ते स महात्मा प्रसीदतु। क्षेत्रज्ञः पञ्चधा भुङ्क्ते
प्रकृतिं बहुभिर्गुणैः मनोगुणाश्च यो भुङ्क्ते स महात्मा प्रसीदतु। सांख्यायोगाश्च ये चान्ये सिद्धाश्चैव महर्षयः यं विदित्वा विमुच्यन्ते स महात्मा प्रसीदतु। नमस्ते सर्वतो भद्र सर्वतोक्षिशिरोमुख निर्विकार नमस्तेस्तु साक्षिभूतहृदि स्थित। अतीन्द्रिय नमस्तुभ्यं लिङ्गेभ्यस्त्वं प्रमीयसे ये तु त्वां नाभिजानन्ति संसारे संसरन्ति ते। रागद्वेषविनिर्मुक्तं लोभमोहविवर्जितम् अशरीरं शरीरस्थं समं सर्वेषु देहिषु अव्यक्तं बुद्ध्यहङ्कारौ महाभूतेन्द्रियाणि च त्वयि तानि न तेषु त्वं तानि न त्वयि। स्रष्टा भोक्तासि कूटस्थो गुणानां प्रभुरीश्वरः अकर्ता हेतुरहितः प्रभुः स्वात्मन्यवस्थितः। नमस्ते पुण्डरीकाक्ष पुनरेव नमोऽस्तु ते। ईश्वरोऽसि जगन्नाथ किमतः परमुच्यते। भक्तानां यद्धितं देव तद्ध्याय त्रिदशेश्वर। मामे भूतेषु संयोगः पुनर्भवतु जन्मनि अहङ्कारेण बुद्ध्या वा तथा सत्त्वादिभिर्गुणैः। मामे धर्मो ह्यधर्मो वा पुनर्भवतु जन्मनि विषयैरिन्द्रियैर्वापि मामे भूयात् समागमः। पृथिवीं यातु मे घ्राणं यातु मे रसनाजलं चक्षुर्हुतासनं यातु स्पर्शो मे यातु मारुतं। शब्दो ह्यकाशमभ्येतु मनोवैकारिकं तथा। अहङ्कारश्च मे बुद्धिं त्वयि बुद्धिः समेतु च। वियोगः सर्वकरणैर्गुणैर्भूतैश्च मे भवेत्। सत्त्वं रजस्तमश्चैव प्रकृतिं प्रविशन्तु मे। निष्केवलं पदं चैव प्रयामि परमं तव। एकीभाव त्वयैवास्तु मामे जन्म भवेत् पुनः। नमो भगवते तस्मै विष्णवे प्रभविष्णवे। त्वन्मन्दस्त्वद्गतप्राणस्त्वद्भक्तस्त्वत्परायणः त्वामेवानुस्मरे देव मरणे प्रत्युपस्थिते। पूर्वदेहकृता ये मे व्याधयस्ते विशन्तु माम्। आर्दयन्तु च दुःखानि प्रविमुञ्चामि यदृणम्। उपतिष्ठन्तु मे रोगा ये मया पूर्वसञ्चिताः। अनृणो गन्तुमिच्छामि तद्विष्णोः परमं पदम्। अहं भगवतस्तस्य मम चासौ सुरेश्वरः। तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। नमो भगवते तस्मै येन सर्वमिदं ततं। तमेव च प्रपन्नोऽस्मि मम यो चास्य चाप्यहम्। इमामनुस्मृतिं नित्यं वैष्णवीं पापनाशनीं। स्वपञ्जाग्रत्पठेद्यस्तु त्रिसन्ध्यं वापि यः स्मरेत्। मरणे चाप्यनुप्राप्ते यस्त्विमां समनुस्मरेत्। अपि पापसमाचारः सोऽपि याति पराङ्गतिम्। अर्चयन्नपि यो देवं गृहे वापि बलिं ददेत्। जुह्वदग्निं स्मरेद्वापि लभते सा पराङ्गतिम्। पौर्णमास्याममावास्यां द्वादश्यां च विशेषतः श्रावयेच्छ्रद्दधानास्तु ये चान्ये मामुपाश्रिताः। नम इत्येव यो ब्रूयान् मद्भक्तः श्रद्धयान्वितः। तस्य स्युरक्षया लोकाः स्वपाकस्यापि नारद। श्रुत्वा तस्य तु देवर्षेर्वाक्यं वाक्यविशारदः। प्रोवाच भगवान् विष्णुर्नारदं जगतो गतिः। भगवानुवाच
हन्त ते कथयिष्यामि मुने दिव्यामनुस्मृतिं मरणो यामुनस्मृत्य प्राप्नोति परमां गतिम् ओङ्कारमादितः कृत्वा मामनुस्मृत्य मन्मनाः एकाग्रप्रयतो भूत्वा इदं मन्त्रमुदीरयेत् अव्यक्तं शाश्वतं देवमनन्तं पुरुषोत्तमं प्रपद्ये प्राञ्जलिर्विष्णुमच्युतं परमेश्वरं पुराणं परमं विष्णुमद्भुतं लोकभावनं प्रपद्ये पुण्डरीकाक्षमीशं भक्तानुकम्पिनं लोकनाथं प्रपन्नोऽस्मि अक्षरं परमं पदं भगवन्तं प्रपन्नोऽस्मि भूतभव्यभवत्प्रभुं स्रष्टारं सर्वभूतानाम् अनन्तबलपौरुषं पद्मनाभं हृषीकेशं पपद्ये सत्यमव्ययं हिरण्यगर्भं भूगर्भम् अमृतं विश्वतोमुखम् अभास्वरमनाद्यन्तं प्रपद्ये भास्करद्युतिं सहस्रशिरसं देवं वैकुण्ठं तार्क्ष्यवाहनं प्रपद्ये सूक्ष्ममचलं वरेण्यमभयप्रदं नारायणं नरं हंसं योगात्मानं सनातनं शरण्यं सर्वलोकानां प्रपद्ये ध्रुवमीश्वरं यः प्रभुः सर्वलोकानां येन सर्वमिदं ततं चराचरगुरुर्देवः स नो विष्णुः प्रसीदतु यस्माज्जातः पुरा ब्रह्मा पद्मयोनिः पितामहः प्रसीदतु स नो विष्णुः पिता माता पितामहः यः पुरा प्रलये प्राप्ते नष्टे लोके चराचरे एकत्तिष्ठति योगात्मा स नो विष्णुः प्रसीदतु चतुर्भिश्च चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां स नो विष्णुः प्रसीदतु पर्जन्यः पृथिवी सस्यं कालो धर्मः क्रियाफलं गुणाकरः स नो बभ्रुर्वासुदेवः प्रसीदतु योगावासनमस्तुभ्यं सर्वावासवरप्रद यज्ञगर्भमहाभाग पञ्चयज्ञनमोऽस्तु ते चतुर्मूर्ते जगद्धाम लक्ष्म्यावासवरप्रद सर्वावासनमस्तेस्तु साक्षिभूतजगत्पते अजेयखण्डपरसो विश्वमूर्ते वृषाकपे त्रिगर्ते पञ्चकालज्ञ नमस्ते ज्ञानसागर अव्यक्तादण्डमुत्पन्नमव्यक्ताद्यः परः प्रभुः यस्मात् परतरं नास्ति तमस्मि शरणं गतः चिन्तयतो हि यं नित्यं ब्रह्मेशा आदयः प्रभुं निश्चयं नाधिगच्छन्ति तमस्मि शरणं गतः जितेन्द्रिया महात्मानो ज्ञानध्यानपरायणाः यं प्राप्य न निवर्तन्ते तमस्मि शरणं गतः एकांशेन जगत्सर्वं यो वष्टभ्यविभूस्थितः अग्राह्यो निर्गुणः शास्ता तमस्मि शरणं गतः दिवाकरस्य सौम्यं हि मध्ये ज्योतिरवस्थितं क्षेत्रज्ञमिति यं प्राहुः स महात्मा प्रसीदतु अव्यक्तमनवस्थानो दुर्विज्ञेयः सनातनः आस्थितः प्रकृतिं भुङ्क्ते स महात्मा प्रसीदतु क्षेत्रज्ञः पञ्चधा भुङ्क्ते प्रकृतिं बहुभिर्गुणैः मनोगुणाश्च यो भुङ्क्ते स महात्मा प्रसीदतु सांख्यायोगाश्च ये चान्ये सिद्धाश्चैव महर्षयः यं विदित्वा विमुच्यन्ते स महात्मा प्रसीदतु
नमस्ते सर्वतोभद्र सर्वतोक्षिशिरोमुख निर्विकार नमस्तेस्तु साक्षिभूतहृदि स्थित अतीन्द्रिय नमस्तुभ्यं लिङ्गेभ्यस्त्वं प्रमीयसे ये तु त्वां नाभिजानन्ति संसारे संसरन्ति ते रागद्वेषविनिर्मुक्तं लोभमोहविवर्जितम् अशरीरं शरीरस्थं समं सर्वेषु देहिषु अव्यक्तं बुद्ध्यहङ्कारौ महाभूतेन्द्रियाणि च त्वयि तानि न तेषु त्वं तानि न त्वयि स्रष्टा भोक्तासि कूटस्थो गुणानां प्रभुरीश्वरः अकर्ता हेतुरहितः प्रभुः स्वात्मन्यवस्थितः नमस्ते पुण्डरीकाक्ष पुनरेव नमोऽस्तु ते ईश्वरोऽसि जगन्नाथ किमतः परमुच्यते भक्तानां यद्धितं देव तद्ध्याय त्रिदशेश्वर मामे भूतेषु संयोगः पुनर्भवतु जन्मनि अहङ्कारेण बुद्ध्या वा तथा सत्त्वादिभिर्गुणैः मामे धर्मो ह्यधर्मो वा पुनर्भवतु जन्मनि विषयैरिन्द्रियैर्वापि मामे भूयात् समागमः पृथिवीं यातु मे घ्राणं यातु मे रसनाजलं चक्षुर्हुतासनं यातु स्पर्शो मे यातु मारुतं शब्दो ह्यकाशमभ्येतु मनोवैकारिकं तथा अहङ्कारश्च मे बुद्धिं त्वयि बुद्धिः समेतु च वियोगः सर्वकरणैर्गुणैर्भूतैश्च मे भवेत् सत्त्वं रजस्तमश्चैव प्रकृतिं प्रविशन्तु मे निष्केवलं पदं चैव प्रयामि परमं तव एकीभाव त्वयैवास्तु मामे जन्म भवेत् पुनः नमो भगवते तस्मै विष्णवे प्रभविष्णवे त्वन्मन्दस्त्वद्गतप्राणस्त्वद्भक्तस्त्वत्परायणः त्वामेवानुस्मरे देव मरणे प्रत्युपस्थिते पूर्वदेहकृता ये मे व्याधयस्ते विशन्तु माम् आर्दयन्तु च दुःखानि प्रविमुञ्चामि यदृणम् उपतिष्ठन्तु मे रोगा ये मया पूर्वसञ्चिताः अनृणो गन्तुमिच्छामि तद्विष्णोः परमं पदम् अहं भगवतस्तस्य मम चासौ सुरेश्वरः तस्याहं न प्रणश्यामि स च मे न प्रणश्यति नमो भगवते तस्मै येन सर्वमिदं ततं तमेव च प्रपन्नोऽस्मि मम यो चास्य चाप्यहम् इमामनुस्मृतिं नित्यं वैष्णवीं पापनाशनीं स्वपञ्जाग्रत्पठेद्यस्तु त्रिसन्ध्यं वापि यः स्मरेत् मरणे चाप्यनुप्राप्ते यस्त्विमां समनुस्मरेत् अपि पापसमाचारः सोऽपि याति पराङ्गतिम् अर्चयन्नपि यो देवं गृहे वापि बलिं ददेत् जुह्वदग्निं स्मरेद्वापि लभते सा पराङ्गतिम् पौर्णमास्याममावास्यां द्वादश्यां च विशेषतः श्रावयेच्छ्रद्दधानास्तु ये चान्ये मामुपाश्रिताः नम इत्येव यो ब्रूयान् मद्भक्तः श्रद्धयान्वितः तस्य स्युरक्षया लोकाः स्वपाकस्यापि नारद श्रुत्वा तस्य तु देवर्षेर्वाक्यं वाक्यविशारदः प्रोवाच भगवान् विष्णुर्नारदं जगतो गतिः भगवानुवाच हन्त ते कथयिष्यामि मुने दिव्यामनुस्मृतिं मरणो यामुनस्मृत्य प्राप्नोति परमां गतिम् ओङ्कारमादितः कृत्वा मामुनुस्मृत्य मन्मना
एकाग्रप्रयतो भूत्वा इदं मन्त्रमुदीरयेत्। अव्यक्तं शाश्वतं देवमनन्तं पुरुषोत्तमं प्रपद्ये प्राञ्जलिर्विष्णुमच्युतं परमेश्वरं पुराणं परमं विष्णुमद्भुतं लोकभावनं प्रपद्ये पुण्डरीकाक्षमीशं भक्तानुकम्पिनं लोकनाथं प्रपन्नोऽस्मि अक्षरं परमं पदं भगवन्तं प्रपन्नोऽस्मि भूतभव्यभवत्प्रभुं स्रष्टारं सर्वभूतानाम् अनन्तबलपौरुषं पद्मनाभं हृषीकेशं पपद्ये सत्यमव्ययं हिरण्यगर्भं भूगर्भम् अमृतं विश्वतोमुखम् अभास्वरमनाद्यन्तं प्रपद्ये भास्करद्युतिं सहस्रशिरसं देवं वैकुण्ठं तार्क्ष्यवाहनं प्रपद्ये सूक्ष्ममचलं वरेण्यमभयप्रदं नारायणं नरं हंसं योगात्मानं सनातनं शरण्यं सर्वलोकानां प्रपद्ये ध्रुवमीश्वरं यः प्रभुः सर्वलोकानां येन सर्वमिदं ततं चराचरगुरुर्देवः स नो विष्णुः प्रसीदतु यस्माज्जातः पुरा ब्रह्मा पद्मयोनिः पितामहः प्रसीदतु स नो विष्णुः पिता माता पितामहः यः पुरा प्रलये प्राप्ते नष्टे लोके चराचरे एकत्तिष्ठति योगात्मा स नो विष्णुः प्रसीदतु चतुर्भिश्च चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां स नो विष्णुः प्रसीदतु पर्जन्यः पृथिवी सस्यं कालो धर्मः क्रियाफलं गुणाकरः स नो बभ्रुर्वासुदेवः प्रसीदतु योगावासनमस्तुभ्यं सर्वावासवरप्रद यज्ञगर्भमहाभाग पञ्चयज्ञनमोऽस्तु ते चतुर्मूर्ते जगद्धाम लक्ष्म्यावासवरप्रद सर्वावासनमस्तेस्तु साक्षिभूतजगत्पते अजेयखण्डपरसो विश्वमूर्ते वृषाकपे त्रिगर्ते पञ्चकालज्ञ नमस्ते ज्ञानसागर अव्यक्तादन्नमुत्पन्नमव्यक्ताद्यः परः प्रभुः यस्मात् परतरं नास्ति तमस्मि शरणं गतः चिन्तयतो हि यं नित्यं ब्रह्मेशा आदयः प्रभुं निश्चयं नाधिगच्छन्ति तमस्मि शरणं गतः जितेन्द्रिया महात्मानो ज्ञानध्यानपरायणाः यं प्राप्य न निवर्तन्ते तमस्मि शरणं गतः एकांशेन जगत्सर्वं यो वष्टभ्यविभूस्थितः अग्राह्यो निर्गुणः शास्ता तमस्मि शरणं गतः दिवाकरस्य सौम्यं हि मध्ये ज्योतिरवस्थितं क्षेत्रज्ञमिति यं प्राहुः स महात्मा प्रसीदतु अव्यक्तमनवस्थानो दुर्विज्ञेयः सनातनः आस्थितः प्रकृतिं भुङ्क्ते स महात्मा प्रसीदतु क्षेत्रज्ञः पञ्चधा भुङ्क्ते प्रकृतिं बहुभिर्गुणैः मनोगुणाश्च यो भुङ्क्ते स महात्मा प्रसीदतु सांख्यायोगाश्च ये चान्ये सिद्धाश्चैव महर्षयः यं विदित्वा विमुच्यन्ते स महात्मा प्रसीदतु नमस्ते सर्वतोभद्र सर्वतोक्षिशिरोमुख निर्विकार नमस्तेस्तु साक्षिभूतहृदि स्थित अतीन्द्रियनमस्तुभ्यं लिङ्गेभ्यस्त्वं प्रमीयसे ये तु त्वां नाभिजानन्ति
संसारे संसरन्ति ते। रागद्वेषविनिर्मुक्तं लोभमोहविवर्जितम् अशरीरं शरीरस्थं समं सर्वेषु देहिषु अव्यक्तं बुद्ध्यहङ्कारौ महाभूतेन्द्रियाणि च त्वयि तानि न तेषु त्वं तानि न त्वयि स्रष्टा भोक्तासि कूटस्थो गुणानां प्रभुरीश्वरः अकर्ता हेतुरहितः प्रभुः स्वात्मन्यवस्थितः। नमस्ते पुण्डरीकाक्ष पुनरेव नमोऽस्तु ते ईश्वरोऽसि जगन्नाथ किमतः परमुच्यते। भक्तानां यद्धितं देव तद्ध्याय त्रिदशेश्वर मामे भूतेषु संयोगः पुनर्भवतु जन्मनि अहङ्कारेण बुद्ध्या वा तथा सत्त्वादिभिर्गुणैः मामे धर्मो ह्यधर्मो वा पुनर्भवतु जन्मनि विषयैरिन्द्रियैर्वापि मामे भूयात् समागमः। पृथिवीं यातु मे घ्राणं यातु मे रसनाजलं चक्षुर्हुतासनं यातु स्पर्शो मे यातु मारुतं शब्दो ह्यकाशमभ्येतु मनोवैकारिकं तथा अहङ्कारश्च मे बुद्धिं त्वयि बुद्धिः समेतु च वियोगः सर्वकरणैर्गुणैर्भूतैश्च मे भवेत् सत्त्वं रजस्तमश्चैव प्रकृतिं प्रविशन्तु मे निष्केवलं पदं चैव प्रयामि परमं तव एकीभाव त्वयैवास्तु मामे जन्म भवेत् पुनः। नमो भगवते तस्मै विष्णवे प्रभविष्णवे त्वन्मन्दस्त्वद्गतप्राणस्त्वद्भक्तस्त्वत्परायणः त्वामेवानुस्मरे देव मरणे प्रत्युपस्थिते पूर्वदेहकृता ये मे व्याधयस्ते विशन्तु माम् आर्दयन्तु च दुःखानि प्रविमुञ्चामि यद्ऋणम् उपतिष्ठन्तु मे रोगा ये मया पूर्वसञ्चिताः अन्ऋणो गन्तुमिच्छामि तद्विष्णोः परमं पदम् अहं भगवतस्तस्य मम चासौ सुरेश्वरः तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। नमो भगवते तस्मै येन सर्वमिदं ततं तमेव च प्रपन्नोऽस्मि मम यो चास्य चाप्यहम् इमामनुस्मृतिं नित्यं वैष्णवीं पापनाशनीं स्वपञ्जाग्रत्पठेद्यस्तु त्रिसन्ध्यं वापि यः स्मरेत् मरणे चाप्यनुप्राप्ते यस्त्विमां समनुस्मरेत् अपि पापसमाचारः सोऽपि याति परां गतिम् अर्चयन्नपि यो देवं गृहे वापि बलिं ददेत् जुह्वदग्निं स्मरेद्वापि लभते सा परां गतिम् पौर्णमास्याममावास्यां द्वादश्यां च विशेषतः श्रावयेच्छ्रद्दधानास्तु ये चान्ये मामुपाश्रिताः नम इत्येव यो ब्रूयान् मद्भक्तः श्रद्धयान्वितः तस्य स्युरक्षया लोकाः स्वपाकस्यापि नारद श्रुत्वा तस्य तु देवर्षेर्वाक्यं वाक्यविशारदः प्रोवाच भगवान् विष्णुर्नारदं जगतो गतिः भगवानुवाच हन्त ते कथयिष्यामि मुने दिव्यामनुस्मृतिं मरणो यामुनस्मृत्य प्राप्नोति परमां गतिम् ओङ्कारमादितः कृत्वा मामुनुस्मृत्य मन्मनाः एकाग्रप्रयतो भूत्वा इदं मन्त्रमुदीरयेत् अव्यक्तं शाश्वतं देव मनन्तं पुरुषोत्तमं प्रपद्ये प्राञ्जलिर्विष्णु मच्युतं परमेश्वरं पुराणं परमं विष्णु
मद्भुतं लोकभावनं प्रपद्ये पुण्डरीकाक्ष मीशं भक्तानुकम्पिनं लोकनाथं प्रपन्नोऽस्मि अक्षरं परमं पदं भगवन्तं प्रपन्नोऽस्मि भूतभव्यभवत्प्रभुं स्रष्टारं सर्वभूतानां अनन्तबलपौरुषं पद्मनाभं हृषीकेशं पपद्ये सत्यमव्ययं हिरण्यगर्भं भूगर्भं अमृतं विश्वतोमुखम् अभास्वरमनाद्यन्तं प्रपद्ये भास्करद्युतिं सहस्रशिरसं देवं वैकुण्ठं तार्क्ष्यवाहनं प्रपद्ये सूक्ष्ममचलं वरेण्यमभयप्रदं नारायणं नरं हंसं योगात्मानं सनातनं शरण्यं सर्वलोकानां प्रपद्ये ध्रुवमीश्वरं यः प्रभुः सर्वलोकानां येन सर्वमिदं ततं चराचरगुरुर्देवः स नो विष्णुः प्रसीदतु यस्माज्जातः पुरा ब्रह्मा पद्मयोनिः पितामहः प्रसीदतु स नो विष्णुः पिता माता पितामहः यः पुरा प्रलये प्राप्ते नष्टे लोके चराचरे एकत्तिष्ठति योगात्मा स नो विष्णुः प्रसीदतु चतुर्भिश्च चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां स नो विष्णुः प्रसीदतु पर्जन्यः पृथिवी सस्यं कालो धर्मः क्रियाफलं गुणाकरः स नो बभ्रुर्वासुदेवः प्रसीदतु योगावासनमस्तुभ्यं सर्वावासवरप्रद यज्ञगर्भमहाभाग पञ्चयज्ञनमोऽस्तु ते चतुर्मूर्ते जगद्धाम लक्ष्म्यावासवरप्रद सर्वावासनमस्तेस्तु साक्षिभूतजगत्पते अजेयखण्डपरसो विश्वमूर्ते वृषाकपे त्रिगर्ते पञ्चकालज्ञ नमस्ते ज्ञानसागर अव्यक्तादण्डमुत्पन्नमव्यक्ताद्यः परः प्रभुः यस्मात् परतरं नास्ति तमस्मि शरणं गतः चिन्तयतो हि यं नित्यं ब्रह्मेशा आदयः प्रभुं निश्चयं नाधिगच्छन्ति तमस्मि शरणं गतः जितेन्द्रिया महात्मानो ज्ञानध्यानपरायणाः यं प्राप्य न निवर्तन्ते तमस्मि शरणं गतः एकांशेन जगत्सर्वं यो वष्टभ्यविभूस्थितः अग्राह्यो निर्गुणः शास्ता तमस्मि शरणं गतः दिवाकरस्य सौम्यं हि मध्ये ज्योतिरवस्थितं क्षेत्रज्ञमिति यं प्राहुः स महात्मा प्रसीदतु अव्यक्तमनवस्थानो दुर्विज्ञेयः सनातनः आस्थितः प्रकृतिं भुङ्क्ते स महात्मा प्रसीदतु क्षेत्रज्ञः पञ्चधा भुङ्क्ते प्रकृतिं बहुभिर्गुणैः मनोगुणाश्च यो भुङ्क्ते स महात्मा प्रसीदतु सांख्यायोगाश्च ये चान्ये सिद्धाश्चैव महर्षयः यं विदित्वा विमुच्यन्ते स महात्मा प्रसीदतु नमस्ते सर्वतोभद्र सर्वतोक्षिशिरोमुख निर्विकार नमस्तेस्तु साक्षिभूतहृदि स्थित अतीन्द्रियनमस्तुभ्यं लिङ्गेभ्यस्त्वं प्रमीयसे ये तु त्वां नाभिजानन्ति संसारे संसरन्ति ते रागद्वेषविनिर्मुक्तं लोभमोहविवर्जितम् अशरीरं शरीरस्थं समं सर्वेषु देहिषु अव्यक्तं बुद्धह्यङ्कारौ महाभूतेन्द्रियाणि च
त्वयि तानि न तेषु त्वं तानि न त्वयि स्रष्टा भोक्तासि कूटस्थो गुणानां प्रभुरीश्वरः अकर्ता हेतुरहितः प्रभुः स्वात्मन्यवस्थितः नमस्ते पुण्डरीकाक्ष पुनरेव नमोऽस्तु ते ईश्वरोऽसि जगन्नाथ किमतः परमुच्यते भक्तानां यद्धितं देव तद्ध्याय त्रिदशेश्वर मामे भूतेषु संयोगः पुनर्भवतु जन्मनि अहङ्कारेण बुद्ध्या वा तथा सत्त्वादिभिर्गुणैः मामे धर्मो ह्यधर्मो वा पुनर्भवतु जन्मनि विषयैरिन्द्रियैर्वापि मामे भूयात् समागमः पृथिवीं यातु मे घ्राणं यातु मे रसनाजलं चक्षुर्हुतासनं यातु स्पर्शो मे यातु मारुतं शब्दो ह्यकाशमभ्येतु मनोवैकारिकं तथा अहङ्कारश्च मे बुद्धिं त्वयि बुद्धिः समेतु च वियोगः सर्वकरणैर्गुणैर्भूतैश्च मे भवेत् सत्त्वं रजस्तमश्चैव प्रकृतिं प्रविशन्तु मे निष्केवलं पदं चैव प्रयामि परमं तव एकीभाव त्वयैवास्तु मामे जन्म भवेत् पुनः नमो भगवते तस्मै विष्णवे प्रभविष्णवे त्वन्मन्दस्त्वद्गतप्राणस्त्वद्भक्तस्त्वत्परायणः त्वामेवानुस्मरे देव मरणे प्रत्युपस्थिते पूर्वदेहकृता ये मे व्याधयस्ते विशन्तु माम् आर्दयन्तु च दुःखानि प्रविमुञ्चामि यदृणम् उपतिष्ठन्तु मे रोगा ये मया पूर्वसञ्चिताः अनृणो गन्तुमिच्छामि तद्विष्णोः परमं पदम् अहं भगवतस्तस्य मम चासौ सुरेश्वरः तस्याहं न प्रणश्यामि स च मे न प्रणश्यति नमो भगवते तस्मै येन सर्वमिदं ततं तमेव च प्रपन्नोऽस्मि मम यो चास्य चाप्यहम् इमामनुस्मृतिं नित्यं वैष्णवीं पापनाशनीं स्वपञ्जाग्रत्पठेद्यस्तु त्रिसन्ध्यं वापि यः स्मरेत् मरणे चाप्यनुप्राप्ते यस्त्विमां समनुस्मरेत् अपि पापसमाचारः सोऽपि याति परां गतिम् अर्चयन्नपि यो देवं गृहे वापि बलिं ददेत् जुह्वदग्निं स्मरेद्वापि लभते सा परां गतिम् पौर्णमास्याममावास्यां द्वादश्यां च विशेषतः श्रावयेच्छ्रद्दधानास्तु ये चान्ये मामुपाश्रिताः नम इत्येव यो ब्रूयान् मद्भक्तः श्रद्धयान्वितः तस्य स्युरक्षया लोकाः स्वपाकस्यापि नारद श्रुत्वा तस्य तु देवर्षेर्वाक्यं वाक्यविशारदः प्रोवाच भगवान् विष्णुर्नारदं जगतो गतिः भगवानुवाच हन्त ते कथयिष्यामि मुने दिव्यामनुस्मृतिं मरणो यामुनस्मृत्य प्राप्नोति परमां गतिम् ओङ्कारमादितः कृत्वा मामुनुस्मृत्य मन्मनाः एकाग्रप्रयतो भूत्वा इदं मन्त्रमुदीरयेत् अव्यक्तं शाश्वतं देव मनन्तं पुरुषोत्तमं प्रपद्ये प्राञ्जलिर्विष्णु मच्युतं परमेश्वरं पुराणं परमं विष्णु मद्भुतं लोकभावनं प्रपद्ये पुण्डरीकाक्ष मीशं भक्तानुकम्पिनं लोकनाथं प्रपन्नोऽस्मि अक्षरं परमं पदं भगवन्तं प्रपन्नोऽस्मि भूतभव्यभवत्
जगत्प्रभुं स्रष्टारं सर्वभूतानाम् अनन्तबलपौरुषं पद्मनाभं हृषीकेशं पपद्ये सत्यमव्ययम् हिरण्यगर्भं भूगर्भम् अमृतं विश्वतोमुखम् अभास्वरमनाद्यन्तं प्रपद्ये भास्करद्युतिं सहस्रशिरसं देवं वैकुण्ठं तार्क्ष्यवाहनं प्रपद्ये सूक्ष्ममचलं वरेण्यमभयप्रदं नारायणं नरं हंसं योगात्मानं सनातनं शरण्यं सर्वलोकानां प्रपद्ये ध्रुवमीश्वरं यः प्रभुः सर्वलोकानां येन सर्वमिदं ततं चराचरगुरुर्देवः स नो विष्णुः प्रसीदतु यस्माज्जातः पुरा ब्रह्मा पद्मयोनिः पितामहः प्रसीदतु स नो विष्णुः पिता माता पितामहः यः पुरा प्रलये प्राप्ते नष्टे लोके चराचरे एकत्तिष्ठति योगात्मा स नो विष्णुः प्रसीदतु चतुर्भिश्च चतुर्भिश्च द्वाभ्यां पञ्चभिरेव च हूयते च पुनर्द्वाभ्यां स नो विष्णुः प्रसीदतु पर्जन्यः पृथिवी सस्यं कालो धर्मः क्रियाफलं गुणाकरः स नो बभ्रुर्वासुदेवः प्रसीदतु योगावासनमस्तुभ्यं सर्वावासवरप्रद यज्ञगर्भमहाभाग पञ्चयज्ञनमोऽस्तु ते चतुर्मूर्ते जगद्धाम लक्ष्म्यावासवरप्रद सर्वावासनमस्तेस्तु साक्षिभूतजगत्पते अजेयखण्डपरसो विश्वमूर्ते वृषाकपे त्रिगर्ते पञ्चकालज्ञ नमस्ते ज्ञानसागर अव्यक्तादण्डमुत्पन्नमव्यक्ताद्यः परः प्रभुः यस्मात् परतरं नास्ति तमस्मि शरणं गतः चिन्तयतो हि यं नित्यं ब्रह्मेशा आदयः प्रभुं निश्चयं नाधिगच्छन्ति तमस्मि शरणं गतः जितेन्द्रिया महात्मानो ज्ञानध्यानपरायणाः यं प्राप्य न निवर्तन्ते तमस्मि शरणं गतः एकांशेन जगत्सर्वं यो वष्टभ्यविभूस्थितः अग्राह्यो निर्गुणः शास्ता तमस्मि शरणं गतः दिवाकरस्य सौम्यं हि मध्ये ज्योतिरवस्थितं क्षेत्रज्ञमिति यं प्राहुः स महात्मा प्रसीदतु अव्यक्तमनवस्थानो दुर्विज्ञेयः सनातनः आस्थितः प्रकृतिं भुङ्क्ते स महात्मा प्रसीदतु क्षेत्रज्ञः पञ्चधा भुङ्क्ते प्रकृतिं बहुभिर्गुणैः मनोगुणाश्च यो भुङ्क्ते स महात्मा प्रसीदतु सांख्यायोगाश्च ये चान्ये सिद्धाश्चैव महर्षयः यं विदित्वा विमुच्यन्ते स महात्मा प्रसीदतु नमस्ते सर्वतोभद्र सर्वतोक्षिशिरोमुख निर्विकार नमस्तेस्तु साक्षिभूतहृदि स्थित अतीन्द्रियनमस्तुभ्यं लिङ्गेभ्यस्त्वं प्रमीयसे ये तु त्वां नाभिजानन्ति संसारे संसरन्ति ते रागद्वेषविनिर्मुक्तं लोभमोहविवर्जितम् अशरीरं शरीरस्थं समं सर्वेषु देहिषु अव्यक्तं बुद्धह्यङ्कारौ महाभूतेन्द्रियाणि च त्वयि तानि न तेषु त्वं तानि न त्वयि स्रष्टा भोक्तासि कूटस्थो गुणानां प्रभुरीश्वरः अकर्ता हेतुरहितः प्रभुः स्वात्मन्यवस्थितः नमस्ते पुण्डरीकाक्ष पुनरेव नमोऽस्तु ते
ईश्वरोऽसि जगन्नाथ किमतः परमुच्यते भक्तानां यद्धितं देव तद्ध्याय त्रिदशेश्वर मामे भूतेषु संयोगः पुनर्भवतु जन्मनि अहङ्कारेण बुद्ध्या वा तथा सत्त्वादिभिर्गुणैः मामे धर्मो ह्यधर्मो वा पुनर्भवतु जन्मनि विषयैरिन्द्रियैर्वापि मामे भूयात् समागमः पृथिवीं यातु मे घ्राणं यातु मे रसनाजलं चक्षुर्हुतासनं यातु स्पर्शो मे यातु मारुतं शब्दो ह्यकाशमभ्येतु मनोवैकारिकं तथा अहङ्कारश्च मे बुद्धिं त्वयि बुद्धिः समेतु च वियोगः सर्वकरणैर्गुणैर्भूतैश्च मे भवेत् सत्त्वं रजस्तमश्चैव प्रकृतिं प्रविशन्तु मे निष्केवलं पदं चैव प्रयामि परमं तव एकीभाव त्वयैवास्तु मामे जन्म भवेत् पुनः नमो भगवते तस्मै विष्णवे प्रभविष्णवे त्वन्मन्दस्त्वद्गतप्राणस्त्वद्भक्तस्त्वत्परायणः त्वामेवानुस्मरे देव मरणे प्रत्युपस्थिते पूर्वदेहकृता ये मे व्याधयस्ते विशन्तु माम् आर्दयन्तु च दुःखानि प्रविमुञ्चामि यद्ऋणम् उपतिष्ठन्तु मे रोगा ये मया पूर्वसञ्चिताः अनृणो गन्तुमिच्छामि तद्विष्णोः परमं पदम् अहं भगवतस्तस्य मम चासौ सुरेश्वरः तस्याहं न प्रणश्यामि स च मे न प्रणश्यति नमो भगवते तस्मै येन सर्वमिदं ततं तमेव च प्रपन्नोऽस्मि मम यो चास्य चाप्यहम् इमामनुस्मृतिं नित्यं वैष्णवीं पापनाशनीं स्वपञ्जाग्रत्पठेद्यस्तु त्रिसन्ध्यं वापि यः स्मरेत् मरणे चाप्यनुप्राप्ते यस्त्विमां समनुस्मरेत् अपि पापसमाचारः सोऽपि याति परां गतिम् अर्चयन्नपि यो देवं गृहे वापि बलिं ददेत् जुह्वदग्निं स्मरेद्वापि लभते सा परां गतिम् पौर्णमास्याममावास्यां द्वादश्यां च विशेषतः श्रावयेच्छ्रद्दधानास्तु ये चान्ये मामुपाश्रिताः नम इत्येव यो ब्रूयान् मद्भक्तः श्रद्धयान्वितः तस्य स्युरक्षया लोकाः स्वपाकस्यापि नारद। विष्णुधर्मेषु अष्टषष्टितमोऽध्यायान्तर्गतं भगवता नारदाय प्रोक्तं श्रीविष्णुस्तोत्रं सम्पूर्णम्।